इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दीपकः सौलङ्की। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याः करियप्पा पथचलन प्राङ्गणे राष्ट्रिय कैडेट कोर एनसीसी इत्यस्य वार्षिक संगमं सम्बोधितवान्। उत्तराखण्ड राज्यम् अनुसूचित जनजातीयान् अतिरिच्य सर्वेभ्यः नागरिकेभ्यः विवाह, विवाहोच्छेद, उत्तराधिकार, सम्पत्ति इत्यादिषु विधिषु समान नागरिक संहितायाः प्रवर्तकं प्रथम राज्यम् अजायत्। आम आदमी पार्टीति दलस्य संयोजकः अरविन्द केजरीवालः दलस्य घोषणापत्रं प्रख्यापयन् दिल्ल्याः जनेभ्यः जये सति प्रपूर्यमाणानि अनेक प्रकरणानि वचांसि अयच्छत्। अपि च अमेरिकादेशेन सर्वविधासु पारदेशिक सहायतासु अवरोधो घोषयता अन्येभ्यः राष्ट्रेभ्यः दीयमानाः सहायताः पुनरीक्षणाय आदेशो दत्तः। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य अवदत् यत् राष्ट्रिय कैडेट कोर्स इति संस्था सर्वदा भारतस्य युवान् राष्ट्रनिर्माणार्थं प्रेरयति, तान् अनुशासनस्य महत्त्वं च शिक्षयति। श्री मोदी नवदेहली नगरस्य करियप्पा परेड ग्राउंड इत्यत्र वार्षिक राष्ट्रीय कैडेट कोर इत्यस्य सभां संबोधयन् आसीत्। जिस कालखंड में देश आजाद हुआ, एनसीसी की शुरुआत भी उसी समय हुई थी। 75 वर्षों के गणतंत्र में भारत के संविधान ने हर समय देश को लोकतांत्रिक प्रेरणा दी, नागरिक कर्तव्यों का महत्व समझाया। इसी तरह एनसीसी ने भी हर समय भारत के नौजवानों को राष्ट्र निर्माण की प्रेरणा दी और उन्हें अनुशासन का महत्व समझाया। श्री मोदी अवदत् यत् देशस्य युवकाः 21 शताब्द्यां भारतस्य विश्वस्य च विकासं निर्धारयन्ति इति। सः तान् वैश्विक कल्याणस्य शक्तिः इति उक्तवान्, तथा च तान् विना विश्वस्य भविष्यस्य कल्पना कर्तुं न शक्यते इति समुदीरितवान्। उत्तराखण्ड राज्यम् अनुसूचित जनजातीयान् जनान् अतिरिच्य सर्वेभ्यः नागरिकेभ्यः विवाह, विवाहोच्छेद, उत्तराधिकार, सम्पत्ति इत्यादिषु विधिषु समान नागरिक संहितायाः प्रवर्तकं प्रथम राज्यम् अजायत्। अस्य विधिनियमस्य लक्ष्यम् अस्ति सर्वेभ्यः नागरिकेभ्यः समानाधिकरणानि सुनिश्चिततया व्यक्तिगत नागरिक विधीनां मानकीकरणम् इति। राज्य मन्त्रिमण्डलेन सद्यः एव यूसीसी इत्यस्य कार्यान्वयनकरणाय नियम विनियमाः स्वीकृताः आसन्। यूसीसी इत्यन्तर्गतं राज्ये धर्मं विनैव कारणं महत्वा अनुसूचित जनजातीयान् जनान् अतिरिच्य नागरिकेभ्यः विवाहादीनां वैधिक्याः साम्यतायाः दानम् अस्ति। लिव इन रिलेशनशिप इत्याख्यै स्वेच्छाचारितायै पञ्जीकरणम् अनिवार्यं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः भुवनेश्वर जनता मैदान इत्यत्र उत्कर्ष ओडिशा मेक इन ओडिशा कॉन्क्लेव इत्यस्य उद्घाटनं करिष्यति। अस्मिन् द्विवार्षिक सम्मेलने 20 पारदेशीय देशैः सह 7,000 प्रतिनिधयः भागं ग्रहीष्यन्ति। आयोजनमिदं ओडिशा राज्यस्य अद्यावधि सज्जतासु बृहत्तमेषु वाणिज्य सम्मेलनेषु अन्यतमम् अस्ति। सम्मेलनमिदम् ऐतिहासिकम् इति सिद्धं भविष्यति, तथा च सुदृढायाः जीवन्ततायाश्च अर्थव्यवस्थायाः आधारं स्थापयिष्यति। सहैव कार्यक्रमोऽयं च कृषकाणाम् आदिवासिनां च कृते विशालान् अवसरान् कल्पयिष्यति इति मन्यते। सम्मेलनावसरे शताधिकेषु MOU इत्येतेषु हस्ताक्षराणि करीयन्ते, येषु 3.5 लाख जनानां कृते वृत्तिसृजनस्य सम्भावना वर्तते। नवदेहली आम आदमी पार्टीति दलस्य संयोजकः अरविन्द केजरीवालः अद्य दिल्ली निर्वाचनात् पूर्वं राष्ट्रिय राजधान्याः जनानां कृते अनेकान् प्रत्यादेशान् घोषयित्वा दलस्य घोषणापत्रं प्रकाशितवान्। अद्य नवदेहली नगरे प्रसारमाध्यमानां
संबोधयन् केजरीवालः आश्वासितवान् यत् यदि सः निर्वाचितः भविष्यति तर्हि अग्रिमेषु 5 वर्षेषु 15 प्रत्यादेशान् पूरयिष्यति इति। सः अवदत् यत् एतेषु 15 प्रत्यादेशेषु वृत्यवसरः, चिकित्सा उपचारार्थं सञ्जीवनी योजना, प्रत्येकस्यै महिलायै प्रतिमासं 2100 रूप्यकाणाम् आर्थिकलाभः, पुरातनजलदेयानां मुक्तिश्च अन्तर्भूताः सन्ति। भाजपा अथ कांग्रेस दले दिल्ली नगरस्य जनानां कृते मिथ्या प्रतिज्ञा कुरुतः इति सः आरोपितवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेश मंत्री एस जयशंकरः अद्यतः यूएई देशस्य 3 दिवसीयायां यात्रायां सम्प्राप्स्यते। अस्यां यात्रावधौ श्री जयशंकरः यूएई देशस्य शीर्ष नेतृभिः साकं द्वयोः देशयोः पारस्परिक सहभागितायाः पुनरीक्षणं करिष्यन्ति। अथ द्विपक्षीय सम्बन्धान् वर्धयितुं नवीन अवसराणां कृते वार्ता विधास्यन्ति। एकस्मिन् वक्तव्ये विदेश मन्त्रालयेन प्रख्यापितं यत् एषा यात्रा द्वयोः देशयोः मध्ये सकल सामरिक सहभागिताम् उन्नयनाय अवसरं प्रदास्यति अथ सम्बन्धेभ्यः नवीनं संवेगमपि प्रदास्यति। बेलारूस देशस्य निवर्तमान राष्ट्रपति अलेक्जेंडर लुकाशेंको अद्य राष्ट्रपति पदाय निर्वाचनं विजितवान्। बेलारूस देशस्य केन्द्रीय निर्वाचन आयोग अनुसारेण श्री लुकाशेंको 86.82% मतं प्राप्तवान्। बेलारूस देशे राष्ट्रपति पदस्य कार्यकालं 5 वर्षात्मकं भवति। श्रीलंका देशे पूर्व राष्ट्रपतेः महिन्द्रा राजपक्षस्य पुत्रः योशिता राजपक्षः अद्य प्रातः कोलंबो मजिस्ट्रेट इति न्यायालयात् कारावासात् आंशिकीं मुक्तिम् अलभत्। सः सम्पत्ति क्रयण सम्बद्धेन भ्रष्टाचारस्य आरोपेण अपराध अन्वेषण विभागेन गृहीतः आसीत्। कोलंबो नगरस्य समीपे रत्मलाना नगरे भू अधिग्रहणस्य अन्वेषणस्य भागरूपेण अधिकारिणः पूर्व नौसेनायाः अधिकारिणां शनिवासरे बेलियाट्टा नगरे निगडितवन्तः आसन्। टेनिस प्रतियोगितायां भारतस्य यूकी भाम्बरी तथा तस्य क्रोएशियन सहभागी इवान डोडिग अद्य सायंकाले फ्रांस देशस्य मॉन्टपेलियर नगरे पुरुषयुगलस्य प्रागुपान्तचक्रीय क्रीडायां जर्मन द्वयं मार्क वॉल्नर तथा जॉकोब श्निटनर इत्येतौ सम्मुखीकरोति। क्रीडा प्रातः 9:15 प्रायः आरप्स्यते। श्वः विजय सुंदर प्रशांत तथा जीवन नेन्दु झेयान इत्येतयोः भारतीय युगलः पुरुष युगलस्य प्रपागुपान्त चक्रीय स्पर्धायां फ्रेंच इटालियन जोनाथन इस्सेरिक तथा फ्लेवियो कोबोल्ली इत्येतयोः युगलयोः साम्मुख्यम् अकुरुताम्। पुरुष हॉकी इंडिया लीग इत्याख्ये खेले यत्र रांची बंगाल इति दलस्य संघर्षः दिल्ली एसजी पाइपर्स इत्यनेन दलेन सह भविष्यति। तत्रैव जेएसडब्ल्यू सूरमा हॉकी क्लब इत्यस्य दलस्य संघर्षः अद्य सन्ध्यायाम् ओडिशायाः राउरकेला इत्यत्र वेदांत कलिंगा लॉन्सर्स इत्यनेन दलेन सह भविष्यति। इदानीं मुख्यवार्ता पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याः करियप्पा पथपचलन प्रांगणे राष्ट्रिय कैडेट कोर एनसीसी इत्यस्य वार्षिक संगमं सम्बोधितवान्। अमेरिका देशेन सर्वविधासु पारदेशिक सहायतासु अवरोधो घोषयता अन्येभ्यः राष्ट्रेभ्यः दीयमाना सहायता पुनरीक्षणाय आदेशो दत्तः इति वार्ताः।